सः दिने सः वयं चलति अहं सः ऋषिकेशं गच्छामि गमिष्यामि सः सः दिने इतोपि अन्ये अहं श्वः प्रातःकाले अष्टवादने हरिद्वारं गमिष्यामि गमिष्यामि समीचीनम् अहं शुक्रवासरे एकादशवादने पुस्तकालयं गमिष्यामि गमिष्यामि बहु सुन्दरं नमो नमः हा भवतु अहं श्वः दिने मध्याह्नकाले द्विवादने कक्षा पाठयामि कक्षा पाठयामि पाठयिष्यामि पाठयिष्यामि अष्टवादने कक्षां गतवान् भविष्यत्काले इदानीं गमिष्यामि त्यजन्तु पठिष्यामि अहं रामायणं पठिष्यामि अहं महाभारतं पठिष्यामि अहं रामचरितमानसं पठिष्यामि अहं श्रीमद्भगवद्गीतां पठिष्यामि एवं प्रकारेण इदानीं वदन्तु पठिष्यामि अहं प्रातःकाले अष्टवादने पुस्तकं पठिष्यामि वदतु अहं प्रातःकाले पूजां करोमि पूजां करिष्यामि महोदय अहम् एकं स्वप्नं दृष्टवान् तत् स्वप्ने अहं दृष्टवान् भविष्यकाले भारतीयप्रौद्योगिकसंस्थानं रुड्कीमध्ये सर्वे छात्राः सर्वे अध्यापकाः संस्कृतेन सम्भाषणं करिष्यन्ति बहु सुन्दरं कियत् सुन्दरं वाक्यम् उक्तवान् महोदय आगमिष्यामि आगमिष्यति मित्रम् आगमिष्यति अहं मित्रेण सह संस्कृतं पठिष्यामि मित्रेण सह संस्कृतं पठिष्यामि वदतु अहं षड्त्रिवादने संगीतं श्रोष्यामि संगीतं श्रोष्यामि बहु सुन्दरं वदतु अहं श्वसदिने प्रातःकाल भूगोलं पठिष्यामि सायं पञ्चवादने कुत्र गमिष्यति कुत्र गमिष्यति वयं श्वः सार्धषट्वादने अत्र आगच्छामि आगमिष्यामि अहं प्रातःकाले अष्टवादने मन्दिरं प्रविशामि मन्दिरं गमिष्यामि अहं रविवासरे प्रातःकाले स्नानपर्यन्तं श्रीमद्भगवद्गीता पठिष्यामि श्रीमद्भगवद्गीतां पठिष्यामि वयं श्वः अष्टवादने क्रीडिष्यामः अहं श्वः पञ्चवादने व्यायामशाला गमिष्यामि शोभनं अहं परस्य मित्रेण सह चलचित्रमन्दिरं गमिष्यामि अहं श्वः षड्वादने चलचित्रं द्रक्ष्यामि परीक्षायां कृते पठिष्यामि इदानीं किञ्चित् भोजनस्य नामानि वदामि यथा सूपः पिबामः वयं तत्र कश्चन आडकीसूपः भवति चणकस्य सूपः भवति मासस्य सूपः भवति सूपः जानन्ति
द्विदलं दालं पुनः रोटिका रोटिका खादामः पुनः शाकं शाकं खादामः वयम् अग्रे किम् ओदनम् ओदनं जानन्ति समीचीनम् अन्यत् किं खादामः वयं गृञ्जनकं रक्तवर्णीयं भवति तस्य वयं तत्र न गृञ्जनकं तस्य रसम् अपि पिबामः वयं तदेव गृञ्जनकं गृञ्जनकं मूलकं सलाटु मध्ये खादामः मूलकं पुनः कर्कटी कर्कटी खादामः वयं सलाटु मध्ये सलाद् खादामः कीरा तदेव अन्यत् किं खादामः सूपं सूप अभवत् इतोपि ओदनं रोटिका दधि दुग्धं जलम् आलुकं पुष्पशाकं पायसं पुष्पशाकं तद्भवति तदेव पुष्पशाकं गृञ्जनकं वृन्ताकं निम्बुकं जम्भीरम् अपि वदन्ति ओदनं द्राक्षाफलं द्राक्षाफलम् आम्रफलं सेवफलं कश्मीरफलं सेव सेवम् अथवा सेवफलं वक्तुं शक्यते यत्र यद् फलं यस्मिन् देशे अधिकं भवति तन्नाम्ना वक्तुं शक्यते इतोपि पुनः सेवफलं बदरीफलं कदलीफलं कलायः हरिणुः मटर् इत्युक्ते हरिणुः प्लाण्डुः प्लाण्डुः श्वः सर्वेभ्यः मध्ये संस्कृतशब्दम् उपयोगं करोतु लशुनम् बद्रीफलम् इत्युक्ते सा सबरी खादितवती न श्रीरामं न तस्य बद्रीफलखादनेन श्रीरामः सन्तुष्टः अभवत् काशीफलं किं भवति काशीफलं तदेव सीताफलं काशीफलं तदेव नारिकेलं नारङ्गं सेवं सेवम् अथवा सेव् फलं जम्बूफलं जामुन् जामुन् इति तस्य इदानीं स्मरणं नास्ति अनन्तरं वदामि बद्रीफलं श्रीरामः खादितवान् यदा वने आसीत् सबरी जानन्ति एका महिला आसीत् सा श्रीराम स्वयं पूर्वं स्वयं खादति अनन्तरं श्रीरामाय ददाति बेर् बेर् इति हिन्दीभाषायां उर्वारुकम् अपि भवति न तदेव मम स्मरणं पुनः उर्वारुकम् तद् किं वदन्ति हिन्दीभाषायां हिन्दीभाषा खर्बूजा वदन्ति हिन्दीभाषायाम् उर्वारुकं तरबूज यथा यदा तरबूज फलं भवति यदा सः बृहद् भवति सः स्वयमेव स्वकीय यत् शाखा भवति स्वयमेव मुञ्चनं भवति तस्य पृथक् भवति तथैव अहं दुष्ट ये मम पापानि सन्ति कष्टानि सन्ति तेभ्यः अहं मुक्तः भवेयं
इति मंत्रे कामना क्रियते। बाला सर्वे श्री रामा।
श्रियमर्जयति यत्र क्षमां श्रियमर्जयति त्यागधनानां तपोनिधीनां त्यागधनानां तपोनिधीनां गाथां गायति कविवाणी गाथां गायति कविवाणी गङ्गाजलमिव नित्यनिर्मलम् गङ्गाजलमिव नित्यनिर्मलम् गङ्गाजलमिव नित्यनिर्मलम् गङ्गाजलमिव नित्यनिर्मलम् ज्ञानं संसति यति वाणी ज्ञानं संसति यति वाणी यत्र च बाला देवी स्वरूपा यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामाः बाला सर्वे श्रीरामाः बाला सर्वे श्रीरामाः बाला सर्वे श्रीरामाः यत्र हि नैव स्वदेह विमोहः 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 युद्धरतानां वीराणां युद्धरतानां वीराणां यत्र हि कृषकः कार्यरतः सन् यत्र हि कृषकः कार्यरतः सन् पश्यति जीवन साफल्यम् पश्यति जीवन साफल्यम् जीवन लक्ष्यं नहि धन पदवी जीवन लक्ष्यं नहि धन पदवी यत्र च परशिव पद सेवा यत्र च परशिव पद सेवा यत्र च बाला देवी स्वरूपा यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामाः बाला सर्वे श्रीरामाः बाला सर्वे श्रीरामाः बाला सर्वे श्रीरामाः एकं द्वे अनन्तरं मिलित्वा गायामः मकुटं मुदति च अस्तु एकं द्वे मृदविरजनन्दनमस्मिन् देशे कामो राम सिद्धवनम् यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामा बाला सर्वे श्रीरामा श्वः कः गातुम् इच्छति कल् कौन् गायन्ते एतत् गीतं प्रयत्नं करोतु स्पर्धा नास्ति कम्पिटिशन् अस्ति भवतः नाम दिगन्तः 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 श्वः एतद् गीतं गास्यति उत्तमं धन्यवादः महोदय समीचीनम् इदानीं वयं किञ्चित् बन्धुवाचकशब्दान् पठामः यथा किं भवति माता माता जानन्ति मातुः माता किं भवति मातामही अस्माकं माता भवति तस्याः या माता भवति सा भवति मातामही माता मही या अस्ति तस्याः माता भविष्यति प्रमाता मही परश्वः प्रपरश्वः माता मातामही प्रमातामही स्पष्टं पुनः वदति पिता पिता यस्ति तस्य पिता भविष्यति पितामहः अतस्य पिता प्रपितामहः प्रपितामहः स्पष्टं यथा भीष्मपितामहः कौरवानां पाण्डवानां च पितामहः आसीत् अतः भीष्मपितामहः पुनः अग्रे पिता भवति तस्य लघुभ्राता भवति तस्य नाम पितृव्यः पितृव्यः पितृ अदव यः य तस्य विसर्गः पितृव्यः तस्य भ्राता कनिष्ठः कनिष्ठः पिता तस्य कनिष्ठभ्राता यदि पिता अस्ति पिता तस्य ज्येष्ठभ्राता भविष्यति ज्येष्ठतातः यथा बडे पिता इति वदामः न हिन्दीभाषायां ज्येष्ठतातः पुनः पुनः अग्रे किं भवति यथा भ्राता भवति भगिनी भ्राता भगिनी पुनः यदि ज्येष्ठभ्राता भवति तु अग्रजः
भ्राता इत्युक्ते अग्रजः, लघु भ्राता अनुजः, तथैव ज्येष्ठ भगिनी अग्रजा, लघु भगिनी अनुजा, पुनः माता अस्ति तस्य भ्राता भवति मातुः भ्राता, तो मातुलः। समीचीनम्। अमातुलस्य पत्नी मातुलानि, मातुलस्य पत्नी मातुलानि, स्पष्टम्। पुनः भगिनी भवति भगिन्याः पुत्रः भवति भागिनेयः, भागिनेयः भगिन्याः पुत्रः भागिनेयः, यथा श्रीकृष्णः कंसस्य भागिनेयः आसीत्। समीचीनम्। यदि भगिन्याः पुत्री भवति तर्हि भागिनेयी, भागिनेयी, ने य तत्र बड़ी ई इति भागिनेयी, स्पष्टम्। पुनः यद् भवति पितृभ्यः, पिता भवति तस्य कनिष्ठ भ्राता पितृभ्यः अथवा ज्येष्ठ भ्राता स्तातः, तस्य पुत्रः भवति भ्रातृजः, भ्रातृजः। वयं पितृभ्यः ज्येष्ठता, वयं भ्राता अस्ति पिता का, भ्रात्रोः पुत्रः भ्रातृजः। स्त्री यदि किं भतीजी अस्ति तर्हि भ्रातृजा। समीचीनम्। भ्रातृजः, भ्रातृजा, समीचीनम्। पुनः यथा अस्माकं किं भवति भ्रातृजा, अन्ये के भवन्ति यथा नाना भवति न, तु यथा पितामह तद् भवति माता मह, मातुः पिता माता मह, पुनः परनाना इति प्रमाता मह, स्पष्टम्। इतोपि लक्ष्मणः सीतायाः किम् अस्ति, तत्र द्विवरः अपि वदन्ति, द्विवरः देवरः अपि वदन्ति, द्विवरः अपि वदन्ति, देवरः इति सम्यक् अस्ति, द्विवरः सम्यक् न, द्वितीयः वरः भविष्यति इति देवरः इति वदन्ति। अग्रे सीता लक्ष्मणस्य किम् अस्ति, भ्रातृजा, भ्रातृजाया, भ्रातृजाया, भ्रातुः पत्नी भ्रातृ भ्राता, तस्य जाया पत्नी भ्रातृजाया, भ्रातृजाया, स्पष्टम्। पुनः अग्रे पाण्डवाः भीष्मस्य के आसन्, पाण्डवः भीष्मस्य पौत्राः, पुत्रः, पौत्रः, प्रपौत्रः, पुत्री, पौत्री, प्रपौत्री, इतोपि बहुशोभनम्। यथा अस्माकं पिता अस्ति, तो पिता माता अस्ति, तो माता या मातुः या माता अस्ति, सा अस्माकं पिता, पितुः किं भविष्यति, श्वश्रु, श्वश्रु, तस्य पतिः किं भविष्यति, श्वशुरः, श्वशुरः। कथं लिखिष्यामः, तद् अस्ति अहं पत्र लेखक लिखित्वा दर्शयामि, श्वशुरः श्वश्रुः, यदि श्वशुरः एतद् भवति किं भवति हिन्दीभाषायां, यदि स्त्रीलिङ्गे एतत् एवमपि लिखितुं शक्नुवन्ति,
इतोपि यथा भगिनी भवति भगिन्याः पतिः किं भविष्यति आहुतः प्रकाश पंत महोदय उपमान आसीत प्रथम दिने आहुतः भगिन्याः पति यस्य अग्ने जी कृष्टे जी समीचीनम् आहुतः अवगत बंधुवाच्य शब्द इदानीं वर्णाः पठामि जी यथा श्वेत वर्णः एतद् वर्णः कः श्वेत वर्णः नील वर्णः नीला अथवा नील वर्णः पुनः हरित वर्णः हरित वर्णः पुनः कृष्ण वर्णः कृष्ण कृष्ण इत्युक्ते कृष्ण वर्णः श्वेत वर्णः अभवत् पुनः पीत वर्णः समीचीनं मुख्य मुख्य ये भवन्ति नील वर्णः अभवत् इतोपि रक्त वर्णः लालंग वर्णः अथवा नील लोहितः गुलाबी पाटल वर्णः पाटल इत्युक्ते गुलाब गुलाबी वर्णः पाटल वर्णः स्पष्टं पुनः वाहनानां नामानि यथा वाहनानां नामानि किं भवन्ति लोकयानम् अत्र वाहने चलन्ति अथवा बस यानम् शक्नुवन्ति लोकयानम् अथवा बस यानम् पुनः यद् वयं पादाभ्यां चालयामः द्विचक्रिका कोऽपि अन्यः चालयति वयं पृष्ठे उपविशामः त्रिचक्रिका इदानीम् इलेक्ट्रानिक् अपि सन्ति पादाभ्यामपि चलन्ति त्रिचक्रिका पुनः बैक् यानम् अथवा मोटर् सैकल् यानमपि वदन्ति सरलरीत्या स्कूटर् यानम् इतोपि कार् यानं बस् यानं रेल् यानम् अथवा लोहपथगामिनी तत् जलयानं वायुयानं विमानं जलपोतः अपि वक्तुं शक्यते इतोपि एते एव सन्ति अस्तु अग्रे जलान्तर्गामिनी इदानीं वेशभूषाणां नामानि पठामः पादाभ्यां अथवा पदातिः अपि भवति अन्तरिक्षयानमपि भवति इतोपि द्वितीयं नाम अपि भवति कार् तु लघु भवति बस् भिन्न भवति कार् तु कोऽपि भवति सेण्ट्रो वेगनार् यत्किमपि अस्ति तद् कार् यानं बस् यानम् इति रोड्वे इत्यादि आधुनिक वस्तूनि सन्ति संस्कृतं प्राचीनभाषा अस्ति तस्मिन् समये एतानि न आसन् तत्र वयम् अग्रे यानं योजयामः कार् यानं बैक् यानं बस् यानं ट्रक् भारवाहकं
त्रिचक्रिका त्रिचक्रिका समीचीनं यथा एतत् किं युतकम् हा युतकम् महोदय सिग्नल् अस्ति सिग्नल् सिग्नल् सूचिका हा सूचिका सूचकः अपि सङ्केतिका वक्तुं शक्यते एतत् किं भवति युतकं युतकस्य वर्णः पीतवर्णः अस्ति एतत् भवति ऊरुकम् ऊरुकं सर्वे बालकाः ऊरुकं धरन्ति समीचीनम् अग्रे ऊरुकम् ऊरुकं युतकं युतकम् ऊरुकम् अग्रे क्रांशुकं यथा अनिल् महोदय धरति करांशुकं करांशुकम् अत्र लिखामि उपरि बिन्दु करांशुकम् यथा पण्डिताः अथवा ते धरन्ति अधः तद् भवति पादांशुकम् अधः धरन्ति पादांशुकम् यथा एषः महोदयः धरति तद् अर्धौ अर्धयुतकं किं भवति अर्धयुतकम् समीचीनं पुनः अग्रे यथा महोदयः धरति उपरि धरति तद् स्वेदकं स्वेदकं पुनः महोदयः धरति स्वेदकं समीचीनम् इतोपि अरविन्द केजरीवाल महोदय किं धारयति पूर्णिका पूर्णिका भवान् गच्छतु पृच्छतु कोट् इति भवति प्रावारकं प्रावारकम् पुनः कण्ठे धरन्ति तत् किं भवति गलबन्धः कट्यां किं धारयामः कटिबन्धः एतद् कटिबन्धः तो शिक्षा फांसी देते हैं और रस्सी जो फांसी देते हैं रज्जू फांसी रज्जू की बहुत जल्द ना जाए रज्जू मिल से क्या रस्सी रस्सी रज्जू सर पर भ्रांति कोट जैकेट कुर्ता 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 अर्धयुक्तमस्ति अर्ध ऊरुकमपि अस्ति अत्र पर्यन्तं धरन्ति तद्वत् अर्धोरुकम् अर्धोरुकं शार्ट् तत्र सन्धि भवति न अर्धोरुकम् अत्र वयं पादे धरामः पादत्राणं पाद इत्युक्ते पैर तस्य रक्षणं करोति पादत्राणं पादरक्षा अपि अस्ति पादरक्षा तद् भवति
चप्पल इति अस्तु अस्तु शू पादुका कृतं सकृत् चरण पादुका पादरक्षा अपि पादत्राणं पादत्राणं पुनः पादरक्षा भरतः रामस्य पादरक्षाणि स्वीकृतवान् राज्यस्य कृते पर्पणस्य कृते चरणपादुकम् करवस्त्रं सरलमस्ति पादत्राणि किं धारयति यदा शैत्यकालः भवति वयं हस्तेपि धरामः हस्तकोषः हस्तकोषः पादे धरामः तत् पादकोषः तो मतलब वो शिरकोषः शिरे कण्ठस्त्राणं टोपिका अपि वदन्ति मक्किका शिरकोषः शिरे यद् धरामः तस्य नाम शिरस्त्राणम् अपि वदन्ति शिरस्त्राणं पुनः शिरस्कम् अपि वदन्ति अथवा टोपिका अपि वदन्ति सिक्खः शिरस्त्राणम् उपयोगं करोति पगडिको पगडिको शिरस्त्राणं पगडि भिन्नं भवति तस्य निमित्तम् अस्तु स्मरणं नागच्छति कटिबन्धः समीचीनम् इतोपि अन्यान् शब्दान् जानीमः यथा अवयवानां नामानि अस्माकं शरीरे अवयवाः भवन्ति अङ्गाः तु मस्तकम् अथवा ललाटम् उपरि किमपि शिरः केशः एक केशः अन्ये केशाः पुनः नेत्रं नासिका मुखं कर्णः कपोलः हस्तः अङ्गुली चिबुकं दन्तः जिह्वा इतोपि पृष्ठं स्कन्धः बाहुः अथवा भुजा मणिबन्धः अत्र भवति मणिबन्धः हस्तः एतत् हस्तः अत्र मणिबन्धः इतोपि अङ्गुली नाखून् तद् नख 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 अथवा नखम् अपि वदति अङ्गुलीयकम् अङ्गुली मध्ये धारणं कुर्वन्ति अङ्गुलीयकम्
उदरम पादः किसके किं महोदय भवान् हस्ते मार्जनं करोति अतः मार्जनी वर्णलेखनी ऋषीणां नामानि तु भवन्तः जानन्ति एव यज्ञोपवीतं परमं पवित्रं इदानीम् अग्रे पठामः यथा किमस्ति एतत् पुरातन बहु पुरातन अस्ति न पुरातनं पत्रम् अस्ति पुरातनं पत्रम् अस्ति नूतनं पत्रम् अस्ति समीचीनं पुरातनं नूतनं समीचीनं पुनः अग्रे चषकः अस्ति चषके किञ्चित् जलम् अस्ति किञ्चित् चषके किञ्चित् जलम् अस्ति यदा पूर्णं भवति चषके पूर्णं जलम् अस्ति पुनः अग्रे दीर्घः यः किं भवति भवनं भवनः भवनं दीर्घम् अस्ति गृहं हर्षः अस्ति विश्वे दरिद्री किञ्चित् अस्ति विश्वे दरिद्री किञ्चित् अस्ति ज्यादा जल है तो ज्यादा बहु जलम अस्ति बहु जलम अस्ति दरिद्री स्वल्पम अस्ति अथवा किञ्चित् जल बहु अधिकं जलम अस्ति बहु अधिकं वदति उन्नतः यथा का अस्ति खलि जानन्ति खलि उन्नतः अस्ति अथवा उष्ट्रः राजस्थाने भवति रेगिस्ताने उष्ट्रः उन्नतः भवति उन्नतः वामनः यथा मूषकः वामनः भवति समीचीनम् अग्रे स्थूलः यथा कोऽपि भवति न स्थूलः स्थूलः बालकः अस्ति स्त्रीलिङ्गे स्थूला यदि कृशः अस्ति तर्हि कृशः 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 कृषिकाय वदन्ति न स्त्रीलिङ्गे कृशा यथा पुल्लिङ्गे स्थूलः स्त्रीलिङ्गे स्थूला एते विशेषणपदानि सन्ति त्रिषु लिङ्गेषु चलन्ति नपुंसकलिङ्गे किं भविष्यति सुमनः कृशः कृशा कृशं स्थूलः स्थूला स्थूलम् एवमेव प्रकारेण भवति यथा उन्नतः बालकः अस्ति उन्नता बालिका अस्ति उन्नतं भवनम् अस्ति समीचीनं पुनः वामनः वामनः बालकः अस्ति वामना बालिका अस्ति समीचीनं वामनं भवनं तु न वक्तुं शक्यते हर्षं भवनम् अस्ति अथवा लघुभवनम् अस्ति ईदृशः
ईदृशः वर्णलेखनी भवतः पार्श्वे अस्ति नास्ति ईदृशः तादृशः मम पार्श्वे नास्ति ईदृशः तादृशः अथवा स्त्रीलिङ्गे अस्ति तर्हि किं भविष्यति ईदृशी एव स्त्रीलिङ्गम् अस्ति न ईदृशी वर्णलेखनी भवतः पार्श्वे नास्ति पुनः चषकः ईदृशः चषकः मम गृहे अपि अस्ति यदि नास्ति तर्हि नास्ति ईदृशः तादृशः स्त्रीलिङ्गे ईदृशी तादृशी नपुंसकलिङ्गे ईदृशं तादृशम् पुनः यदि पृच्छामः कीदृशः कीदृशा लेखनी अस्ति प्रश्ने किं भवति कीदृशः पुल्लिङ्गे कीदृशः बालकः अस्ति स्त्रीलिङ्गे कीदृशी कीदृशी बालिका अस्ति नपुंसकलिङ्गे कीदृशं भवनम् अस्ति उन्नतं भवनम् अस्ति अथवा शोभनं भवनम् अस्ति उत्तमं भवनम् अस्ति एकसप्ताह पूर्वे संस्कृत संस्कृतकक्षाः कीदृशः आसीत् अद्य कीदृशः अस्ति कक्षा स्त्रीलिङ्गम् अस्ति अतः कीदृशी आसीत् अद्य कीदृशी अस्ति ईदृशी भाषा ईदृशः तत्र स्त्रीलिङ्गे तु ईदृशः ईदृशी ईदृशं पुल्लिङ्गे ईदृशः पुनः स्त्रीलिङ्गे ईदृशी एव ईदृशी पुनः स्त्रीलिङ्गे ईदृशम् संस्कृतं कीदृशं भाषा विश्वे नास्ति सदृशं तत्र सदृशं भवति सदृशं तादृशः तादृशः तादृशी तादृशं तादृशम् भारतसदृशः देशः विश्वे नास्ति भारतसदृशी सभ्यता अथवा संस्कृति विश्वे नास्ति सदृशं सदृशः सदृशी सदृशम् पुनः यथा निश्चयेन अहं निश्चयेन संस्कृतं वक्तुं शक्नोमि अहं निश्चयेन संस्कृतभाषणं कर्तुं शक्नोमि अहं निश्चयेन वैज्ञानिकः भविष्यामि अथवा अहं निश्चयेन अभियन्ता भविष्यामि निश्चयेन बहि अन्तः जानन्त्येव बहि अन्तः स्वच्छ प्रकोष्ठस्य बहि अत्र अन्तः यदि भारतवर्षं वदामः तर्हि सदृशं यदि देशः वदामः तर्हि सदृशः तद्विशेषेण विशेषभावः भवति भारत जैसा देश कहीं नहीं है जैसे भारत भारत देशम
कीदृशः अस्ति कैसा है भारतः पुनः यदा वद आपके जैसा वदाम भवादृशः आपके जैसा भवादृशः और स्त्रीलिंगे भवादृशी भवादृशी प्रतिभा कस्यापि अन्तः नास्ति आपकी जैसे प्रतिभा कस्यापि अन्तः नास्ति अथवा भवादृशम् लेखने से आवश्यकता अस्ति लेखितुं शक्नुवन्ति न भवादृशम् इतोपि प्राणिनां नामानि जानन्ति एव गजः कुक्कुरः सिंहः अश्वः मृगः सिंहः हरिणः मार्जारः अथवा बिलालः शुनकः कुक्कुरः कुक्कुटः चषकः श्वानः शुनकः कुक्कुरः मूषकः कुक्कुरः कुक्कुरः कुक्कुरस्य अर्थः शुनकः विसर्ग पुल्लिंगे स्त्रीलिंगे मार्जारी अथवा बिडालः बिडाली बिडालः अपि भवति मार्जारः तत्र गीतमस्ति न मार्जाला रे मार्जाला तो तत् बालकः भवति अतः सः ऋकारस्य लकार उच्चारणं करोति वस्तु शुद्धमस्ति मार्जारः काकः कच्छपः पुनः शुकः खगः खगः इत्युक्ते तत्र सर्वे आगच्छन्ति जाति अस्ति उल्लूकः खग अस्ति सूर्य एक नाम अस्ति खगाय नमः नमस्कारः सूर्य खग न ख इत्युक्ते तत्र ब्रह्माण्डे अथवा आसमाने अस्तु गगने ग इति गच्छति अस्तु खगः जाते खग अस्ति अत्र खग पक्षीनां कृते संस्कृत शब्द हिंदी शब्द आंग्ल शब्द अग्रे एकवारम् अहम् अद्यतनः पञ्चाङ्गं पठितुम् इच्छामि पञ्चाङ्गं भवान् सर्वे श्रुतवन्तः तिथि वारं नक्षत्रं योगं कर्णं योगं कर्णम् इत्युक्ते अनन्तरं यदा समयं भविष्यति चिन्तयामः अद्यतनं पञ्चाङ्गं षोडश अधिकं नवदशम्
षोडशाधिकम् एकशतोत्तरम् पञ्चसहस्रम् युगाब्दः कलियुग अभी तक कितने साल हो गया 5116 इंडियन कैलेंडर के अनुसार परसों से नौ संवत्सर है विक्रम संवत शालवा हंसक वर्ष प्रतिपदा लूनर कैलेंडर के अनुसार और सोलर कैलेंडर के अनुसार कुछ प्रांतों में भारत में करते हैं बंगाल उड़ीसा असम पंजाबी वैशाखी 15 अप्रैल सो कॉन्स्टेंट डेट है बट महाराष्ट्र कर्नाटक आंध्र तेलंगाना उत्तर भारत में मून गति के अनुसार हम समय का विभाजन है भारत में वो कलयुग अवधि जो है 500 से कलयुग में एक साल चेंज हो जाएगा अभी 5116 चल रहा है द्वय नाम संवत्सर उत्तरायणम समिति शिशिर ऋतु फाल्गुन मास कृष्णपक्ष चतुर्दशी तिथि शतभिषम नक्षत्र अद्य गुरुवास उत्तर भारते पूर्णिमा मासं चलति अत्र चैत्रं चलति दक्षिण भारते अमावस्यां मासा सन्ति मासा सन्ति तो फाल्गुन मास चलती अद्यतन दिन सर्वेषा कृते शुभम भूयात तो एक पंचांग अस्त तो कोई परसों जो भी नव संवत्सर है हिंदू नव संवत्सर कहते हैं भारत के तरफ से जो समय का विभाजन है जो नॉलेज है कोई थोड़ा रिसर्च करके बोल सकते हैं तिथि वार नक्षत्र योग जो कॉन्सेप्ट कैसे आया है यदि भवान इच्छति कोई पर्सनल इंटरेस्ट है तो अद्य क्विज अस्ति क्विज इत्युक्ते गण कथम भविष्य गण टीम बहु अत्र बहुगणा सन्ति अत्र बहुगणा न सन्ति किञ्चित् जनः केचित् जनः अत्र आगच्छन्तु अस्तु यथा ह्यः वयं निश्चयं कृतवन्तः यथा अहं सामान्यज्ञानम् अपि पृच्छामि ज्ञानस्य विषये अपि पृच्छामि एवं वयं किं किं पठितवन्तः तस्य बारे अपि पृच्छामि सम्यक् अस्ति प्रथमः प्रश्नः किं भविष्यति अस्य गणस्य कृते अस्तु गणस्य नाम अपि लिखामः अथवा प्रथमः गणः द्वितीयः वा शिवाजी रणप्रतः शिवाजी गणः तत्र संस्कृतदिनं कदा आचर्यते संस्कृतदिनं कदा भविष्यति अहमपि चलिष्यामि न तिथि किम् अस्ति रक्षाबन्धने अहं वदामि संस्कृत स्वतन्त्रतादिवस कदा भविष्यति भवान् किं वदिष्यति 15 अगस्त् यदा रक्षा संस्कृतदिनं कदा भविष्यति तर्हि भवान् तिथि वदति
शुक्ल पक्ष पूर्णिमा श्रावणमासम् एकमस्ति श्रावणमासे एकपूर्णमस्ति पूर्णिमा कदा भविष्यति भारतदेशे नदी नद्यः सन्ति गंगा गोदावरी सरस्वती महानदी किन्तु केवलम् एकः नदः अस्ति तस्य नाम किम् भवान् नाम नदी नदी सन्ति नद्यः सन्ति गंगा यमुना गोदावरी महानदी सरस्वती किन्तु केवलं केवलः एकः नदः एतस्य गणस्य कृते मेल् रिवर् ब्रह्मपुत्र पुत्री नास्ति पुत्र परि कावेरी एकै मेल् ब्रह्मपुत्र प्रतिदिनं बहूनि समाचारपत्राणि आगमिष्यन्ति आगच्छन्ति किन्तु केवलम् एकं संस्कृतेन आगच्छति तस्य नाम किम् कोऽपि न जानाति संस्कृत न्यू डेली संस्कृत दैनिक पत्रम् आम् दैनिक समाचारपत्रं संस्कृतं समाचारं आल् इण्डिया रेडियो अस्ति अस्तु समस्या नास्ति वयं किं किम् उत्तरम् अस्ति सुधर्मा मैसूरतः आगच्छति मैसूर् मध्ये प्रकाशयति डेली न्यूस् पेपर् प्रतिदिनं संस्कृते अस्तु शून्यं नावश्यकं नावश्यकं अस्तु संस्कृतभाषा अस्ति तत्र एकः मुनिः आसीत् अस्तु एकः मुनिः आसीत् पाणिनिमुनिः सः संस्कृतस्य व्याकरणस्य रचनां कृतवान् सः पाणिनिसूत्राणि लिखितवान् पाणिनिसूत्राणि मध्ये कति सूत्राणि सन्ति यदि सम्यक् भविष्यति सर्वे मिलित्वा ॐ वदिष्यामः अस्तु नास्ति ॐ अस्तु भीष्मपितामहः आसीत् महाभारते तस्य बाल्यकालस्य नाम किम् आसीत् करस्य उत्थानं करोतु अहं पृच्छामि देवव्रतः अत्र महोदय एकः प्रश्नः आगतः एषः महोदय पृच्छति यदि चम्बल् नदी भवति चम्बल् नदी अस्ति अथवा नदः अस्ति चम्बल् नदी अस्ति नदः किमर्थम् अस्ति
तस्य हिंदी विड्थ किम् अस्ति विड्थ अस्ति क्षेत्रं सामान्यतः नद्या विड्थ अस्ति 1 किलोमीटर् गंगा पश्चिम बंगाल मध्ये गंगा 2 किलोमीटर् अस्ति किन्तु ब्रह्मपुत्रस्य मिनिमम् 2 किलोमीटर् अस्ति अन्य 8 किलोमीटर् अस्ति तस्य कृते बहु जलं जलम् अस्ति तस्य कृते नदम् पश्चिमबङ्गप्रदेशे दामोदरी अनन्तरं चर्चा कुर्मः एकम् अङ्कं प्राप्तवान् इदानीं वयं किं किं पठितवन्तः तस्य उपरि प्रश्नानि भविष्यन्ति कोग्निजेन्स् कदा भविष्यति यः जानाति सः हस्तम् उत्थाय यदि जानाति हस्तम् उत्थायतु अहं पृच्छामि पूर्णं वाक्यं वदतु भवती सृष्टिप्रदर्शनं कदा आसीत् सृष्टिप्रदर्शनं यः जानाति हस्तम् उत्थाय त्रयोदश पञ्चदश पर्यन्तं पर्यन्तं यदि अस्ति पहले क्या होगा अगर पहले क्या है एक उत्तर उत्तर त्रयोदशतः पञ्चदश पर्यन्तं कदा षष्ठी कस्मिन् मासे मार्च् मासे कोऽपि प्रतिदिन ईवनिङ्ग् से शुरू कोऽपि पूर्णं परिचयं ददातु कोऽपि दातुं शक्यते भवतः अथवा भवत्याः पूर्णपरिचयः किं किम् अस्ति नाम अस्ति मूलस्थानम् अस्ति भवान् भवतः विभागः किमस्ति भवान् कुत्र निवसति ऐटि रूकी मध्ये भवनस्य नाम प्रकोष्ठस्य संख्या अस्ति भवनस्य नाम प्रकोष्ठस्य संख्या और भवतः गृहे कः कः अस्ति तत् सन्ति कः कः अस्ति भवतः गृहे के सन्ति के सन्ति मम नाम सोनाली अस्ति मम गृहं पटना नगरे अस्ति मम गृहे मम पिता माता भगिनी अनुजा च सन्ति अहं जैव प्रौद्योगिकी विभागे पठामि च भारतीय प्रौद्योगिकी संस्थाने पठामि अहं संस्कृतं वदामि वदिष्यामि च Thank you.
अहम् एकं प्रश्नं पृच्छामि, एकं वाक्यं वदामि, भवान् तस्य बहुवचन भवान् बहुवचने वदतु, एवं तदुपरान्तं तदनन्तरं लिङ्ग अपि परिवर्तनं करोतु, लिङ्गस्य परिवर्तनमपि करोतु. बालिका नगरं गतवती. परिवर्तन बहुवचने प्रथम बहुवचने वदतु. बहुवचने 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 पुल्लिंगे गतवन्त्यः गतवत्यः न नास्ति गतवत्यः. हाँ कॉपी लिंग परिवर्तन करो तो बालिका नगरं गतवती. बालिका नगरं गतवान. हाँ समय करो. ओह एक आम तो एकम वाक्य बनामी भवान तस्य ताल परिवर्तन करो तो भविष्यकाले किं भविष्यति भूतकाले किं भविष्यति किंतु मा वदतु केवलं हस्तम् उत्थायतु. अहं कोटानगरं गच्छामि. पूर्णम् उत्थायतु. अर्धहस्तम् अस्ति पूर्णहस्तम्. भवान् भविष्यकाले भविष्यकाले अहं कोटानगरं अहं कोटानगरं गच्छामि. अहं कोटानगरं गमिष्यामि. भवान् बहुवचने भूतकाले वदतु. वयं कोटानगरं गमिष्यामः. भूतकाले बहुवचने कः विजयी अभवत्? कथमासीत् प्रश्नः प्लीस् यदि कल् सन्ध्यासमये दीक्षासमारोहः अस्ति समाजनिधिकार्यक्रमम् अपि अस्ति कल बहुत सारे कार्यक्रम अभी चल रहा है. कल शाम से रविवार तक आईआईटी कैंपस में बहुत सारे प्रोग्राम चल रहा है और कल के लिए प्रोफेसर एसपी सिंह महोदय ह्यूमैनिटीज डिपार्टमेंट विभाग अध्यक्ष आगमिष्यति. प्रोफेसर महावीर अग्रवाल उपकुलपति उत्तराखंड संस्कृत विश्वविद्यालय. तो प्रश्न ये कि कल हम नहीं आ पाएंगे ये तो निश्चय है. ऐसा कोई है तो हाथ उठाइए. कल हम नहीं आ पाएंगे क्योंकि कुछ वरिष्ठ लोगों को बुलाएंगे अगर हम नहीं आएंगे तो अच्छा नहीं. इतने दिन से रेगुलरली सिंसियरली आए हैं. यदि इसमें अगर 10-15 लोग नहीं आ पाएंगे तो हम कार्यक्रम शिफ्ट कर सकते हैं. ऐसे एक विचार है 6 से 6:30 हम सबको एक एक यहाँ पे आके आधा मिनट 1 मिनट फिर देखेंगे. 3 प्रश्न है. 4 एक्सपेक्ट करके हम यहाँ आए थे. आने के पहले हमारे मन में कुछ सब पोस्टर देखकर नोटिस देकर हम आए थे और ये 8 दिन जो चला है इसके विषय में हमारे अंदर जो भी प्लस माइनस है वो कुछ विषय
और हम भविष्य में संस्कृत क्लब माध्यम से आप क्या चाहते हैं और कैसे आप इवॉल्व होना चाहते हैं, केवल एक मिनट में टू पॉइंट बता देंगे। हर एक कौन है तो लगभग 30 संख्या है, कह सकते हैं सर 3 प्रश्न, एक तो क्या एक्सपेक्ट करके यहाँ पे आए थे और यहाँ पर आपको कैसा लगा और भविष्य में आप कैसे इन्वॉल्व होना चाहते हैं अगर चाहते हैं, कोई सोच नहीं है वॉलंटरी, और संस्कृत क्लब से क्या एक्सपेक्ट कर रहे हैं, क्या क्या आगे एक्सपेक्ट कर रहे हैं, जितना हो सकता है उतना बैठ कर बहुत ही बीच में ऐड कर दीजिए, पर आपको लगता है बहुत ज्यादा समय ले रहा है, कितने बोल दीजिए कोई दिक्कत नहीं, अगर पहले प्रैक्टिस करके लिख के आइए जल्दी हो जाएगा, तुरंत बोल रहा है तो कर सकते हैं, जब इतना मैंने पिकअप आए हैं महाराष्ट्र में जाएंगे 60-60 अगर ये करेंगे 6:30 को आएंगे गेस्ट, वो लोग आने के बाद हमारा परफॉर्मेंस आरम्भ होगा, कोई नाटक हास्य कणिका गीतम व्यक्ति गीतम सामूहिक गीतम कोई सुभाषितम कथा, ये सब जितना भी करेंगे वो करने के बाद उनका अंतिम में 10-10 मिनट पूर्व बात करने के बाद समाधि निधि कार्यक्रम समाप्त होगा, तो 7:30 पर्यंत कार्यक्रम भविष्य में, यहाँ अभी जितने लोग हैं सब कल पक्का रहेंगे, आप एक जो तीन ठीक है बाकी सब रहेंगे ना, क्योंकि एक बार हम शिफ्ट करेंगे फिर मंडे ट्यूजडे थोड़ा वो टेम्पो कम हो जाता है, सो लेट अस फिनिश इट, भगवान श्वः न आगमिष्यति अस्तु, पर निश्चय ना कॉन्टैक्ट में रहो तो संस्कृत क्लब से, और कुछ कल के लिए अभ्यास किस ने किया है, कल कुछ निश्चय निर्णय लिए थे ना, हाथ से करके कौन कौन बोलेंगे, सुजीत महोदय गीतम अभ्यास महोदय उत्तम, और आपका जिसका भी अभ्यास चाहिए अभी थोड़े 5-10 मिनट अभ्यास करके चले जाइए, कल थोड़े कॉन्फिडेंटली उनके सामने हम कर सकते हैं, वो कुछ नहीं बोलेंगे अगर गलत होगा तो, कुलपति आ रहे हैं संस्कृत विश्वविद्यालय का, कल क्लास नहीं होती इतना समय लगेगा, जो भी करना है परफॉर्मेंस में अभी तो अभ्यास करिए, टीचर हमारे साथ रहेंगे पूरा प्रैक्टिस भी होते, तो षड्वद ने कल श्वः आगंतुं शक्नोति किम्, आप आएंगे ना सकल निश्चय भवन आगे भवन का सर्वे फीडबैक बहु आवश्यक संस्कृत क्लब कार्यक्रम कृते अस्त एकत्रतम मिलित्वा गायामः, एकं द्वे अहं वदामि मिलित्वा गायामः, थोड़ा कोशिश करेंगे जितना हो सकता है उतना बिना देखे गाए गाने के लिए, जहाँ याद नहीं है वहाँ नीचे लिखेंगे, एकत्रतम एकं द्वे शुभरात्रि पुनर्मिलामः।